तंत्रयुक्ति प्राचीना भारतीय शोधाभिव्यक्ति पद्धति अस्मिन् व्याख्यानक्रमे तृतीये प्रविभागे स्मः। तंत्रयुक्त्यवगाहनं सोदाहरणं कुर्वन्तः स्मः। तत्र विशेषेण विषयनिर्माणाय विषयवस्तुनः अत्यन्तम् उपयोगिनः सज्जीकरणाय एकादशयुक्तयः मार्गं निर्दिशन्ति इति प्रतिज्ञातं। ताः युक्तयः सलक्षणं सोदाहरणं प्रतिपादिताः। अधुना स्ट्रक्चर् ग्रन्थप्रबन्धनं शोधप्रबन्धस्य स्वरूपं तत्र 12 तंत्रयुक्तयः सहकुर्वन्ति इत्ययं द्वितीयः युक्तिसमूहः अस्माभिः परीक्ष्यते। ग्रन्थप्रबन्धनाय शोधप्रबन्धसंरचनाय च 12 तंत्रयुक्तयः सहकुर्वन्ति। अस्य युक्तिसमूहस्य विषये चिन्तनं सोदाहरणं सलक्षणम् अधुना क्रियते। कास्ताः 12 तंत्रयुक्तयः याः स्ट्रक्चर् शोधग्रन्थस्य स्ट्रक्चर् स्वरूप आपादने सहकुर्वन्ति इति चेत् अत्र वैशिष्ट्यं नाम 12 तंत्रयुक्तयः याः सन्ति तत्र युगलता भवति बहूनां तेषां तंत्रयुक्तीनां मध्ये। तासां तंत्रयुक्तीनां मध्ये अधिकरणं विधानम् एकः गणः, उद्देशः निर्देशः एकः गणः, पूर्वपक्षः उत्तरपक्षः इति एकं युगलम्, अतिक्रान्तावेक्षणम् अनागतावेक्षणम् इति अन्यद् एकं युगलम्, अतिदेशः प्रदेशः, अन्ते च प्रसङ्गः विपर्ययः इति एवं 12 युक्तयः भवन्ति। एतासां 12 युक्तीनाम् इदानीं सलक्षणं सोदाहरणं चिन्तनं कुर्मः। अधिकरणं नाम किम्? यमर्थम् अधिकृत्य उच्यते तदधिकरणम् इति तस्य निर्वचनं करोति आचार्यः कौटिल्यः। तस्य उदाहरणम् एवमस्ति। कौटिल्यार्थशास्त्रस्य अत्यन्तम् आरम्भे एव पृथिव्याः लाभे पालने च यावन्त्यर्थशास्त्राणि पूर्वाचार्यैः कृतानि प्रायशः तानि संहृत्य एकमिदम् अर्थशास्त्रं कृतम् इति अधिकरणतन्त्रयुक्तेः प्रयोगस्थलमिदम् इति स्वयम् आचार्यः कौटिल्यः कथयति। अस्य कः अर्थः इति चेत् एनं विचारमेव अधिकृत्य अग्रे ग्रन्थे प्रतिपादनं कृतमस्ति इति आरम्भे प्रतिज्ञा कर्तव्या। अत्र पश्यन्तु उदाहरणं कथमस्ति इति। समग्रस्य अर्थशास्त्रस्य विषयवस्तुनः समीचीनः तत्र प्रबोधः आदौ एव कृतः। आचार्याः कौटिल्याः कथयन्ति यत् अर्थशास्त्रं नाम किं? पृथिव्याः लाभः पालनं च। अर्थशास्त्राणि एतद्विषये पूर्वाचार्यैः कृतानि एव। तर्हि अस्मिन् अर्थशास्त्रे किं क्रियते? तानि संहृत्य एकमिदम् अर्थशास्त्रं कृतम् इति। तन्नाम आदौ अर्थशास्त्रस्य निर्वचनं क्रियते। पूर्वमेव आचार्यैः एतद्विषये कथितम् अन्यैः इति उच्यते। अस्मिन् ग्रन्थे नूतनं किं सम्पाद्यते इत्येतदपि सूच्यते। तन्नाम
तेषां सर्वेषां मतानां संग्रहं कृत्वा तत्र मतभेदो जनानां मा भूदिति कृत्वा तेषां संग्रहं कृत्वा तत्र उचितविचाराणां प्रतिपादनं निर्णयानां कथनम् अस्मिन् ग्रन्थे क्रियते इति शोधसारः ग्रन्थसारः एव अधिकरणतन्त्रयुक्त्या अस्माभिः ज्ञातुं शक्यते। तत्र येषु दिनेषु तत्र शोधग्रन्थस्य शीर्षकम् इति उच्यते। शोधग्रन्थस्य शीर्षकं तत्र अधिकरणतन्त्रयुक्तिः इति परिगणयितुं शक्यते, अथवा तत्र शोधसारः अब्स्ट्राक्ट् इति उच्यते। अत्र अब्स्ट्राक्ट् मध्ये अपि च अधिकरणतन्त्रयुक्तेः प्रयोगः कर्तुं शक्यते, यत्र ग्रन्थस्य विषयः, एतद्विषये नावीन्यं किम्, अत्र विशिष्य अस्मिन् ग्रन्थे तत्र प्रतिपाद्यमानप्रक्रिया का इत्येतत् सर्वं संक्षेपेण सूचनीयं, येन अध्येतॄणाम् अग्रे तत् पठनप्रवृत्तिः भवति इति। एवमेव आयुर्वेदे वयं पश्यामः, चरकसंहितायाः आरम्भे अधिकरणतन्त्रयुक्तेः इदम् उदाहरणं प्रदीयते। विघ्नभूता यदा रोगाः प्रादुर्भूताः शरीरिणां तदा भूतेष्वनुक्रोशं पुरस्कृत्य महर्षयः समेताः पुण्यकर्माणः पार्श्वे हिमवतः शुभे इति चरकसंहितायाः अधिकरणतन्त्रयुक्तिः। तस्य प्रयोगस्थलमिदं। रोगाः जनानां कार्येषु विघ्नभूताः भवन्ति, तर्हि जनेषु कृपावन्तः महर्षयः मिलितवन्तः, तत्र चर्चां कृतवन्तः रोगाणां निवारणं कथं करणीयम् इति। अतः रोगः रोगनिवारणं बहूनाम् आचार्याणां विचारग्रहणपुरस्सरं रोगनिवारणोपायसूचनम् इति चरकसंहितायां यत् कृतं तत् केषुचन श्लोकेषु अत्र प्रतिपादितमस्ति। अतः एतान् श्लोकान् पठन्ति तर्हि अवश्यमेव अस्य ग्रन्थस्य अयं विषयः इति ते स्पष्टबोधं प्राप्नुवन्ति, अग्रे च तद्विषये प्रवृत्ताः भवन्ति। योगशास्त्रेऽपि वयं पश्यामः, अथेत्ययमधिकारार्थः योगानुशासनं शास्त्रमधिकृतं वेदितव्यम् इति। तन्नाम अथ योगानुशासनम् इति प्रथमं सूत्रं पातञ्जलयोगसूत्राणां, तस्य व्यासभाष्ये अथ इति पदं प्रयुक्तम्। अथ इति पदम् अधिकारार्थः इति तस्य अर्थः सूचितः भाष्यकारेण। अधिकारो नाम कः? नाम योगानुशासनं शास्त्रम् अधिकृतं वेदितव्यं। नाम योगस्य पूर्वाचार्यमतेन संकलय्य प्रतिपादनं तत्र योगानुशासनम् इत्युच्यते। तत् अस्मिन् ग्रन्थे बोध्यते इति तत्र अथ योगानुशासनम् इति तत्र अथपदेन तत्र अस्य ग्रन्थस्य अधिकरणं कथितम् इति ज्ञेयम्। इत्येवं योगशास्त्रे वा भवतु, आयुर्वेदशास्त्रे वा भवतु, तत्र कौटिल्यार्थशास्त्रे वा भवतु, ग्रन्थस्य आदौ एव ग्रन्थगतविषयाणां तत्र सम्यक् प्रतिपादनं करणीयम्। अत्र कश्चन विशेषः अपि उपलक्षयितुं शक्यः। आयुर्वेद उदाहरणे अपि पूर्वाचार्याः, तत्र महर्षयः, अर्थशास्त्रे अपि पूर्वाचार्याः, अत्र योगशास्त्रे अपि अनुशासनमिति अनुसृत्य कृतं शासनं, पूर्वाचार्यमतम् अनुसृत्य कृतं शासनम् इति। अतः तत्र तस्य ग्रन्थस्य वंशानुगतता, परम्परानुगतता, शास्त्र अनूचानपरम्परागतता अपि तत्र सूचनीयमस्ति।
इति तत्र अधिकरणतन्त्रयुक्त्या इदमपि ग्रहीतुं शक्यते, अर्थादपि अयमपि सिद्ध्यति इति ज्ञातुं शक्यते। एवञ्च तत्र शोधसारः इति यदुच्यते शोधग्रन्थस्य शीर्षकमिति वा, तत्र विशिष्य अवधानं देयम् इति तन्त्रयुक्तयः अस्मान् बोधयन्ति। इयं तन्त्रयुक्तिः अधिकरणतन्त्रयुक्तिः शोधग्रन्थस्य शीर्षकं वा शोधसारः वा यथा कथञ्चित् रचनीयः तत्र अनवधानं भवेदिति कदापि मा भूत्। यतोहि जनानां तत्र प्रवेशे प्ररोचनम् अनेनैव भवति। तस्मात् तत्र अधिकरणतन्त्रयुक्तेः समीचीनः प्रयोगः करणीयः। तस्माद् अनुसन्धाता तत्र ग्रन्थस्य प्रयोजनम् उपपत्तिं च तत्रैव शोधसारे शीर्षके वा यथा तत्र किञ्चित् संक्षेपेण सूचयितुं शक्येत तथा कुर्यात् इति। अनन्तरञ्च तत्र यदि शक्यं ग्रन्थस्य रचनास्वरूपमपि शोधसारे सः सूचयितुं शक्नोति, एब्स्ट्राक्ट् इति मध्ये। तस्मात् परीक्षकाः अपि शोधशीर्षकं शोधसारं वा सम्यक् सूक्ष्मेक्षिकया दृष्ट्वा तत्र कियान् परिश्रमः कृतः अस्ति शोधकृता इति तत्र च तेषां कार्यस्य प्रतिफलनं कथं शीर्षके शोधसारे च वर्तते इति ते सम्यक्, नाम यदि शोधग्रन्थः विश्वरूपाकारः तर्हि तस्य तत्र रूपरेखा तत्र शोधशीर्षके वा शोधसारे वा अधिकरणतन्त्रयुक्तिस्मारिताः सन्तः शोधकर्तारः कुर्युः। परीक्षकाश्च तत्र अधिकरणतन्त्रयुक्तिम् उपयुज्य तत्र सूक्ष्मेक्षिकां शोधकर्तुः सूक्ष्मेक्षिकां सः द्रष्टुं शक्नुयात्। कदाचित् कानिचन शीर्षकाणि तादृग्विधानि भवन्ति यत् तेषां पठनेनैव समग्रग्रन्थस्य स्वरूपं सम्यक् अवबोद्धुं शक्यते। कदाचित् शोधशीर्षकम् अन्यद् वदति, शोधग्रन्थस्य अन्तः अन्ये एव विषयाः निरूपिताः भवन्ति इति तथा मा भूत् इति तत्र अधिकरणतन्त्रयुक्तिः स्मारयति। द्वितीया युक्तिः विधानतन्त्रयुक्तिः। अस्य च पूर्वतनयुक्तेश्च सम्बन्धः वर्तते, तदपि अग्रे उच्यते। विधानं नाम किं? शास्त्रस्य प्रकरणानुपूर्वी विधानम् इति। शास्त्रं यद् रच्यते तत्र नाना प्रकरणानि चैप्टर्स् इति उच्यते। तेषां सर्वेषाम् आनुपूर्वी का अस्ति? प्रथमं कः अध्यायः, अनन्तरं कः अध्यायः, प्रथमं किम् अधिकरणम्, अनन्तरं किम् अधिकरणं, प्रथमं किं प्रकरणम्, अनन्तरं किं प्रकरणं, प्रकरणानां तत्र प्रवाहः कथमस्ति, एकैकः अपि विषयविभागः सम्यक् तत्र प्रकरणानुपूर्व्यां तत्र प्रदर्शितः अस्ति न वा इत्यादि सर्वं तत्र बहु सूक्ष्मेक्षिकया परिशील्य तत् आनुपूर्वी योजनीया। तदेव आधुनिकयुगे कंटेंट इति उच्यते, टेबल ऑफ कंटेंट्स इति उच्यते। टेबल ऑफ कंटेंट्स विषये अपि दत्तावधानैः भवितव्यं शोधकर्तृभिः। पूर्वं तावद् 11 युक्तिभिः ग्रन्थस्य विषयनवनीतं सृष्टं महता प्रयत्नेन। तद् नवनीतस्य विनिमयः करणीयः, तदा प्रकरणशः विभागः करणीयः शोधनवनीतस्य। तत्र जागरूकता आवाहनीया। तस्मात् विधानतन्त्रयुक्त्या प्रकरणानां क्रमः सम्यक् निरूपणीयः। तत्र ज्ञातात् अज्ञातांशं प्रति वा, स्थूलात् सूक्ष्मविषयं प्रति वा कश्चन क्रमः स्वीकरणीयः। तदनुसारं प्रकरणानां योजनं करणीयं। तत्र बाह्यप्रपञ्चात् आन्तरिकप्रपञ्चं प्रति वा अथवा आन्तरिकप्रपञ्चात् बाह्यप्रपञ्चं प्रति वा केनापि क्रमेण, यथा तत्र प्रमाणेषु प्रत्यक्षम्, अनुमानम्, आगमः इत्येवं तेषु कश्चन
तत्र प्रकरणक्रमस्य तारतम्यमस्ति। एवमेव तत्र प्रमाणेषु यथा क्रमः अस्ति एवमेव स्वग्रन्थस्य क्रमे अपि तत्र काचित् युक्तिसङ्गता आनुपूर्वी भवेत्। अस्य उदाहरणमपि स्वयम् आचार्यः कौटिल्यः स्वस्य ग्रन्थे एव प्रदर्शयति। तत्र प्रथमाधिकरणं विनयाधिकरणं, तस्य स्वरूपं कथमस्ति? विद्यासमुद्देशः, वृद्धसंयोगः, इन्द्रियजयः, अमात्योत्पत्तिः, अन्ते आत्मरक्षितकम् इत्येवम् 18 प्रकरणानि प्रथमे अधिकरणे वर्तन्ते। कदाचित् वयं प्रकरणानां शीर्षकं पठामः, ओ विनयाधिकरणम् इत्यस्मिन् विनयाधिकरणसम्बद्धाः इमे विषयाः सम्यक् प्रतिपादिताः इति वयं सम्यक् ज्ञातुं शक्नुमः। एवमेव अन्येष्वपि ग्रन्थेषु तत्र विधानम् इत्यस्याः तन्त्रयुक्तेः प्रयोगः अस्माभिः द्रष्टुं शक्यः। विशिष्य राजशेखरस्य तत्र ग्रन्थे वयं द्रष्टुं शक्नुमः। तत्र काव्यालङ्कार ग्रन्थे काव्यालङ्कारसूत्रे तत्र अयं प्रकरणाधिकरणसमुद्देशः, शास्त्रसङ्ग्रहः, शास्त्रनिर्देशः, काव्यपुरुषोत्पत्तिः, पदवाक्यविवेकः, पाठप्रतिष्ठा इत्यादि आरभ्य देशकालविभागः, भुवनकोशः इति कविरहस्यं प्रथमम् अधिकरणम् इति। एवम् एकैकस्यापि अधिकरणस्य प्रकरण आनुपूर्वी प्रदर्शनीय। यावन्ति अधिकरणानि, प्रथमम् अधिकरणसंरचना, अधिकरणेषु यानि प्रकरणानि तेषामपि प्रवाहः समीचीनतया करणीयः। पूर्वाचार्यैः कृतः एव। टेबल् आफ् कण्टेण्ट्स् इति उच्यते, आधुनिकं तत् पदमिव दृश्यते, किन्तु तत्र टेबल् आफ् कण्टेण्ट्स् इत्येतत् शास्त्रप्रकरणानुपूर्वी विधानम् इत्यनेन पूर्वमेव अस्माकं ग्रन्थेषु, प्राचीनग्रन्थेषु वर्तते। तस्य महत्त्वमपि वर्तते इति वयं ज्ञातवन्तः। एवञ्च अनुसन्धाता यथा विषयवस्तु सम्यक् रचयेत् तथा प्रकरणक्रमसंरचनामपि सम्यक् कुर्यात्। एवमेव तत्र सुसम्बद्धता, क्रमेण च विषयविकासः तत्र प्रकरणानुपूर्व्या प्रदर्शिता स्यात्। तथा सः शास्त्रकारः, ग्रन्थकर्ता, शोधकृत् प्रकरण अनुपूर्वीं संरचयेत्। अनुक्रमणिकां परीक्षकः अपि सम्यक् पश्येत्, तत्र कथं तत् कृतमस्ति इति। सोऽपि मौल्यमापनस्य एकः अंशः। अनुक्रमणिकायाः साधुतया शोधकर्तुः शास्त्रनिष्ठा, बौद्धिकप्रौढता अपि, बुद्धिमत्ता अपि तत्र प्रकटिता भवितुमर्हति इत्येवं तत्र विधानतन्त्रयुक्तिः अपि विशिष्टा एव। अधिकरणतन्त्रयुक्त्या विषयः कः इति प्रतिपादितं, स एव विषयः कथं नानाप्रकरणेषु तत्र विकसितः वर्तते इति प्रदर्शनं विधानतन्त्रयुक्त्या क्रियते। तत्र उपस्थापनम् अधिकरणतन्त्रयुक्त्या, तत्र विषयविभागप्रदर्शनं विधानतन्त्रयुक्त्या इत्येवं तयोः युगलता समीचीना। या युगलता अस्ति, अयं द्वन्द्वः अस्ति, अयं तत्र द्वयोः संयोजनं यदस्ति तद् अवश्यमेव शोधकर्तृभिः अवलोकनीयम्। अग्रिमं युगलमस्ति उद्देशः निर्देशः इति। उद्देशतन्त्रयुक्तेः निर्वचनं वयं पश्यामः। समासवाक्यम् उद्देशः इति। संग्रहेण कथनम् उद्देशः। निर्देशस्यापि व्याख्यानम् अधुनैव कर्तव्यं। निर्देशो नाम व्यासवाक्यं। यत् समासवाक्येन उच्यते सः उद्देशः, तेनैव क्रमेण तस्य विस्तारः यदा क्रियते सः निर्देशः इत्युच्यते। उदाहरणार्थं विद्या विनयहेतुः इन्द्रियजयः इति तत्र कौटिल्य अर्थशास्त्रस्य उदाहरणम्। उद्देशतन्त्रयुक्तिः तत्र इन्द्रियजयः इति कथयति।
अस्यैव निर्देशतन्त्रयुक्तिसन्दर्भे वयं यदा पश्यामः इन्द्रियजयशब्दस्य विस्तारः बहु सम्यक् क्रमेण कृतः भवति। अस्य सङ्ग्रहेण कथनम् अत्र कृतम्, अस्यैव वाक्यस्य व्यवस्थितविकासः अग्रे निर्देशतन्त्रयुक्त्यां वयं द्रष्टुं शक्नुमः। अन्यशास्त्रेषु अपि वयं पश्यामः, अष्टाङ्गहृदयसूत्रे वायुः पित्तं कफश्चेति त्रयो दोषाः समासतः इति वाक्यं। वायुः पित्तं कफः इति त्रयः दोषाः इति अत्र उद्देशवाक्यम्। एतदनन्तरं क्रमेण वायोः विषये वातस्य विषये विवरणं क्रियते, तदनन्तरं पित्तस्य विषये विवरणं क्रियते, अनन्तरञ्च कफस्य विषये विवरणं क्रियते। त्रयः दोषाः नामसङ्कीर्तनपुरस्सरम् उल्लिखिताः। येनैव क्रमेण ते दोषाः कथिताः तेनैव वातपित्तकफक्रमेण अग्रिमेषु श्लोकेषु विचारप्रतिपादनं यत् क्रियते सः निर्देशः, अस्य संक्षेपेण कथनम् उद्देशः। एवमेव प्रसिद्धतर्कसङ्ग्रहग्रन्थेपि वयं पश्यामः, द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावाः सप्तपदार्थाः इति अयं क्रमः कृतः अस्ति। नवद्रव्याणि द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावाः नवद्रव्य सप्तपदार्थाः अत्र कथिताः। येनैव क्रमेण अत्र सप्तपदार्थाः उक्ताः, आदौ द्रव्यनिरूपणम्, अनन्तरं गुणनिरूपणम्, अनन्तरं कर्मनिरूपणम्, अनन्तरं सामान्यः, अनन्तरं विशेषः, अनन्तरं समवायः, अन्ते च अभावः। य एव क्रमः आदौ प्रतिज्ञातः तं क्रमम् अनतिलङ्घ्य अग्रे प्रतिपादनं विषयविस्तारः सः निर्देशः। क्रमस्य प्रतिज्ञा अत्र उद्देशः इत्युच्यते। योगसूत्रे अपि वयं द्रष्टुं शक्नुमः, प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः इति चित्तवृत्तीनां पञ्चानां नाम्ना सङ्कीर्तनं कृतमस्ति। पञ्चानां नामोल्लेखः कृतः षष्ठे सूत्रे प्रथमपादे। सप्तमात् सूत्रादारभ्य प्रथमं प्रमाणस्य, अनन्तरं विपर्ययस्य, अनन्तरं विकल्पस्य, अनन्तरं निद्रायाः, अन्ते च स्मृतेः निर्वचनं तत्र सूत्रेषु कृतमस्ति। सः निर्देशः अयम् उद्देशः। एवमेव वयं पश्यामः गीतायामपि तद् उद्देशो नाम समासवाक्यम् इत्यस्य अर्थः गीतायामपि अस्माभिः द्रष्टुं शक्यः। येष तु उद्देशतः प्रोक्तः विभूतेर्विस्तरो मया। विभूतेः विस्तरः उद्देशतः प्रोक्तः, संक्षेपतः प्रोक्तः इति अयमेव अर्थः गीतायामपि दृश्यते। तर्हि संक्षिप्तकथनम् उद्देशः इति वयम् अवगन्तुं शक्नुमः। यस्यैव विस्तारः निर्देशतन्त्रयुक्त्या करणीयः। तर्हि यदि उद्देशतन्त्रयुक्तिः प्रयोक्तव्या तर्हि के विषयविभागाः सन्ति एकैकस्मिन् प्रकरणे इति अवलोकनीयं। पूर्वम् अधिकरणतन्त्रयुक्त्या विधानतन्त्रयुक्त्या समग्रस्य ग्रन्थस्य स्वरूपं चिन्तितम्। इदानीम् एकैकमपि प्रकरणं प्रविशामः, एकैकस्मिन्नपि प्रकरणे उद्देशः भवेत्, निर्देशो भवेत्। तर्हि तत्र के विषयाः केन क्रमेण वक्तव्याः इति आवलिः कर्तव्या, तत् प्रतिपादनीयम्। तदर्थं सूक्ष्मं चिन्तनम् आवश्यकं। समग्रग्रन्थस्य प्रतिप्रकरणं यद् उच्यते तस्य ज्ञानं तत्सर्वम् आवश्यकं भवति। अतः प्रत्येकस्य विभागस्य संरचनाविषये अवधानम् अपेक्षितं। तदवधानम् उद्देशनिर्देशतन्त्रयुक्ती आनयतः। एवं परीक्षकः अपि उद्देशनिर्देशतन्त्रयुक्तिप्रयोगम् अभिवीक्ष्य सः निर्णयं कर्तुं शक्नोति, कथं सावधानतया सूक्ष्मेक्षिकया अनेन ग्रन्थस्य ग्रथनं कृतमस्ति इति।
उद्देशतन्त्रयुक्तेः तु विवरणं कृतं, तदङ्गतया एव निर्देशतन्त्रयुक्तेः कथनं कृतम्। अथापि निर्देशतन्त्रयुक्तिः अपि पृथगेव तत्र शास्त्रे पठ्यते। तस्मात् निर्देशतन्त्रयुक्तेः निर्वचनं किम् इति द्रष्टव्यं। यथा उद्देशः समासवाक्यं, निर्देशः व्यासवाक्यं निर्देशः। व्यासो नाम न महर्षिः व्यासो नाम विस्तारः इति। समासो नाम संक्षेपः, व्यासो नाम विस्तारः। यदेव संक्षेपेण कथितम्, आवलीरूपेण कथितं, लिस्टिंग एन्यूमरेटिंग इति उच्यते, आवलीरूपेण कथितं, तेनैव क्रमेण आवलिक्रमेण विचारस्य व्यवस्थापनं कथनं निर्देशः भवति। तत्र विद्याविनयहेतुः इन्द्रियजयः इत्युक्तम् आचार्येण कौटिल्येन। तर्हि इन्द्रियजयः इत्यस्य विस्तारः कथं क्रियते इति चेत् अस्मिन् तदर्थमपि प्रयोगः प्रदर्श्यते आचार्येण कौटिल्येन। ते वदन्ति कर्णत्वगक्षिजिह्वाघ्राणेन्द्रियाणां शब्दस्पर्शरूपरसगन्धेषु अप्रतिपत्तिः इन्द्रियजयः। इन्द्रियजयः इत्युक्तं। तर्हि कानि इन्द्रियाणि? इन्द्रियाणि नाम कर्णत्वगक्षिजिह्वाघ्राणं, घ्राणानि इति पञ्चेन्द्रियाणि। इन्द्रियाणां जयः इत्युक्तं। जयो नाम कः? प्रत्येकम् इन्द्रियस्य विषयः भवति। कर्णस्य शब्दः, त्वचः स्पर्शः, अक्ष्णः रूपं, जिह्वायाः रसः, घ्राणेन्द्रियस्य च गन्धः। एतेषु इन्द्रियाणां स्वविषयेषु एतेषु क्रमपठितेषु अप्रतिपत्तिः, अप्रवेशः, असंस्पर्शः सः इन्द्रियजयः इति। नाम समासेन उक्तस्य इन्द्रियजयस्य कथं व्यवस्थितं तत्र व्यसनं कृतमस्ति तदिदं व्यासवाक्यं निर्देशः इत्युच्यते। तर्हि एतत् सर्वं मनसि सम्यक् तिष्ठति। उद्देशनिर्देशक्रमपालनं क्रियते चेत् तत् ग्रन्थस्वरूपस्मरणे अत्यन्तं सहकारी भवति। ग्रन्थगतविचाराणामपि तेनैव मनसि सम्यक् तत्र स्फुरणमपि भवति। यतोहि अस्माकं शास्त्रे अपि उच्यते पुस्तकस्थातु या विद्या परहस्तगतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनं। विद्या पुस्तकस्था एव न भवेत्, विद्या कार्यकाले समुपतिष्ठेत। तदर्थं ग्रन्थस्य स्वरूपं तथा भवेत् येन स्मरणं तेन सुकरं भवेत्। उद्देशनिर्देशयोः पालनं यदि क्रियते तर्हि तत् स्मृतौ तिष्ठति। स्मृतौ तिष्ठति चेत् कार्यकाले समुत्पन्ने तस्य स्मरणमायाति। एवञ्च शास्त्रानुसारं जीवनं यापयितुं तस्य कार्यान्वयनं कर्तुं सहकरोति। अतः उद्देशनिर्देशौ रिसर्च मेथडालजी इत्यपेक्षया शास्त्रविचारस्य कार्यान्वयने उद्देशनिर्देशयोः महत् योगदानं यदस्ति तद् अवश्यमेव गभीरतया अवगन्तव्यं। तस्मात् शोधकर्तृभिः उद्देशनिर्देशयोः सम्यक् पालनं करणीयं। पूर्वमेव प्रदर्शितं योगसूत्र उदाहरणमपि अत्र अस्ति। प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः इत्युक्तं। तदनन्तरं प्रत्यक्षानुमानागमाः प्रमाणानि इति प्रथमं प्रमाणस्य। अनन्तरं विपर्ययः उक्तः अस्ति। विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् इति। अनन्तरं विकल्पः उल्लिखितः आदौ आदिमे सूत्रे, शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। अनन्तरं निद्रायाः उल्लेखः, अभावप्रत्ययालम्बना वृत्तिर्निद्रा। अन्ते च प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः, स्मृतेः विषये उल्लेखः। अनुभूतविषया सम्प्रमोषः स्मृतिः इत्येवं प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः इति सूत्रं षष्ठं सूत्रं प्रथमपादस्थं योगसूत्राणाम् उद्देशवाक्यं।
शिष्टानि एकादश संख्यापर्यन्तं यानि सूत्राणि नाम एकादश सूत्रपर्यन्तं यानि सूत्राणि तानि सर्वाण्यपि तत्र निर्देशवाक्यापन्नानि इत्येवम् उद्देशनिर्देशयुगलम् अस्माभिः अवगन्तव्यम्। आरम्भवाक्ये अनुसन्धाता यं क्रमं सः कथयति परवर्ती विस्तारः तेन सह सुसम्बद्धः अस्ति वा इति सः परिशीलयेत्। यतोहि स्वस्यैव ग्रन्थः अस्तव्यस्तो न भवेत्। अनेन च संरचनायाः अखण्डता प्रस्तुतेः प्रभावशीलता च साध्यते इति ज्ञातव्यं। परीक्षकाणामपि तत्र उद्देशनिर्देशयोः तत्र सुसङ्गत्या तस्य सम्बन्धः कियान् दृढः अस्ति इति सः परीक्षणं कुर्यात्। तेन च तत्र कियता अवधानेन शोधकर्ता कार्यं कृतवान् अस्ति इति सः ज्ञातुं प्रभवेत्। अन्यदपि अत्र वैशिष्ट्यं परीक्षकः द्रष्टुमर्हति। कश्चन जटिलविचारः भवति, जटिलविचारश्चेदपि how does he break it down into sections and divisions इति समीचीनतया शोधकर्ता जटिलः क्लिष्टः विचारः चेदपि तं सम्यक् प्रविभागगतं यदि कर्तुं शक्नोति तर्हि तस्य स्पष्टचिन्तनस्य अयम् आदर्शः भवति। अयं स्पष्टचिन्तनवान् अस्ति, तेन जटिलानां क्लिष्टानामपि विचाराणां सः व्यवस्थितविषयविभागं कृत्वा तमेव क्रमम् अनुसरन् विषयप्रतिपादनमपि कृतवान् इति तस्य बौद्धिकक्षमता, शोधकर्तुः या बौद्धिकक्षमता सा अपि अभिव्यक्ता भवति। एवम् अस्माभिः एतावता चतस्रः युक्तयः दृष्टाः सन्ति। यत्र अधिकरणं तन्नाम ग्रन्थ शोधस्य शीर्षकं, शोधग्रन्थस्य सारो वा संक्षेपेण वक्तव्यः, तत्र प्रतिज्ञातव्यः, प्रतिज्ञाक्रमेण विधानतन्त्रयुक्त्या तत्र प्रकरण विभागः अनुपूर्वी आरचनीया। अनन्तरं यदि वयम् एकैकं प्रकरणं प्रविशामः तत्र उद्देशः करणीयः, नाम तत्र उल्लिख्यमानानां विषयाणाम् आवलिः प्रदातव्या। तेनैव क्रमेण तत्र विषयविस्तारः निर्देशतन्त्रयुक्त्या कर्तव्यः इति आरम्भतः तत्र कथं सः शोधग्रन्थः विकासं प्राप्नुयात्। एताः तन्त्रयुक्तयः चतस्रः, द्वादशसु चतस्रः तन्त्रयुक्तयः अस्माभिः अवलोकिताः, ताः प्रदर्शयन्ति।